श्रीसूर्याष्टोत्तरशतनामस्तोत्रम्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः। शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वभूतनिषेवितः मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः जयो विशालो वरदः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्य भिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः। पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोंशुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वभूतनिषेवितः। मणिः सुवर्णो भूतादिः कामदः सर्वतोमुखः। जयो विशालो वरदः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टोत्तरशतं प्रोक्तं शक्रेण धीमता। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामानवाप्तवान्। सुरपितृगणयक्षसेवितं ह्यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिधेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् सपुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। समुच्यते शोकदवाग्निसागरा लभेत कामान् मनसा यथेप्सितान्। इति श्रीमन्महाभारते अरण्यपर्वणि सूर्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।